शरदं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहार्निशम् अनेकदन्तं भक्तानां एकदन्तं उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः सच्चिदानन्दरूपाय व्यापिने परमात्मने नमो वेदान्तवेद्याय गुरवे बुद्धिसाक्षिणे गुरवे सर्वलोकानां अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः गुरवे सर्वलोकानां विषये भवरोगिणां हृदये सर्वविद्यानां दक्षिणामूर्तये नमः अनन्तनामधेयाय सर्वकालविदायिने नमस्तमन्तवाक्षाय विश्वायकपते नमः सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा पद्मपत्रविशालाक्षि पद्मकेसरवर्णिनि नित्यं पद्मालया देवी रामान् पातु सरस्वती शरदिन्दुविकासमन्दहासं वरविन्दे वरलोचनाभिरामम् अरविन्दसमानसुन्दरास्यम् अरविन्दासनसुन्दरी वासे कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणु करे कङ्कणं सर्वाङ्गे हरिचन्दनं केतनयं कण्ठे च मुक्तावली गोपश्रीकविवेष्टितो जयते गोपालचूडामणिः करारविन्देन परारविन्दं मुकारविन्दे विनिवेशयन्तं पत्रस्य पत्रस्य पुटेशयानं बालं मुकुन्दं मनसा स्मरामि श्रीराघवं शशरात्मकमप्रमेयं सीतापतिं रघुकुलान्वयरात्मदीपम् आजानुभावम् अरविन्ददलायदाक्षं रामं सीताचरविनाशकरं नमामि बालरामायणं बालकाण्डः तपस्वाध्यायने दत्तं तपस्वीं वासिकाम्बरं नारदं परिपाप्तच्च वाल्मीकिर्मुनिपुङ्गवं योन्वस्त्रीं साम्प्रतं लोके गुणवाङ्कस्य वीर्यवान् धर्मज्ञस्य कृतज्ञस्य सत्यवाक्योद्यतः चारित्रेण चकोरितः सर्वभूतेषु कोरितः विद्वान् कः का समर्थस्य कस्यैकप्रियदर्शनः आत्मवान् को विद्युमान् को सूर्यकः कस्य विद्यति देवास्य जातनोषस्य संयुगे एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हीने महत्त्वं समदोषि ज्ञातुमेवं विदं नरं श्रुत्वा चैतस्य लोकाग्नो वाल्मीकिर्नारदो वचः श्रूयतामिति सामन्त्रियः प्रपुष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव त्वया कीर्तिदा गुणाः मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः महोरस्को महेश्वासो पूरजत्ररवीन्द्रमः आजानुबाहु सुशिराः सुललाटः सुमेक्रमः
समः समविभक्ताङ्गः तेज्ञरावणः प्रजापवः दीनवक्षः विशालाक्षो लक्ष्मीवान् शुभलक्षणः श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामे नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने।